जय हरी बोल, हरी बोल, हरी हरी बोल, हरी बोल, हरी। जय जय श्री जगन्नाथ। हरि ओम। भद्रं कर्णेभिः व्यशीमहि देवहितं ददायुः सदमिन्नो शरदो अन्ति देवाजतरानुसगर जरसन्तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरेकतर्जुगन्तोः भदिर्तिघोर अदिति अन्तरिक्ष्यामदिति माता न पिता शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वत्र शान्ति शान्तिरेव शान्तिः साम शान्तिरेधि। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायतम् अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता आदित्यदेवता रुद्रादेवता मरुतो देवता बृहस्पतिर्देवतेन्द्रो वरुणदेवता। ॐ शान्तिः शान्तिः शान्तिः। यो शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वज्ञ शान्ति शान्तिरेव शान्तिः साम शान्तिरेधि। यतो यत समीहते ततो न अभयं कुरु तन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। गणानां त्वां गणपतिग्नो हवामहे प्रियाणां त्वां प्रियपतिग्नो हवामहे निधीनां त्वां निधिपतिग्नो हवामहे पशो मम। जय जय श्री जगन्नाथ। जय।